ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ षोडशोऽध्यायः। श्रीभगवानुवाच अवयं सत्त्वसंशुद्धिर्ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अहिंसा सत्यमक्रोधस्त्यागः शान्तिर्पैशुनम् दयाभूते स्वलोलुप्तं मार्दवम् वीरजापलम् तेजः क्षमा धृतिः शौच मद्रोहो नातिमानिता भवन्ति सम्पदं दैवी मभिजातस्य भारत दम्भो दर्पो भिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थसम्पदमासुरी दैवी सम्पद् विमोक्षाय निबन्धाय सुरीमता मा शुचः सम्पदं दैवी मविजातोषि पाण्डव द्वौ भूत सर्गौ लोकेऽस्मिन् दैव आसुरैव च दैवो विस्तरसः प्रोक्तः आसुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जना न विदुरासुरा न शौचं नापि चाचारो न सत्यं तेषु विद्यते असत्यमप्रतिष्ठं ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यते कामहेतुकम् एतां दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माण क्षयाय जगतो हितः काममाश्रित्य दुष्पूरं दम्भमानमदान्विताः मोहाद् गृहीत्वा सदिग्राहान् प्रवर्तन्ते शुचिव्रता चिन्तामपरिमेयां च प्रलयान्तामुपाश्रिता कामोपभोगपरिमा एतावदिति निश्चिता आशापाश सतैर्बद्धा कामक्रोधपरायणा ईहन्ते कामभोगार्थ मन्यायेनार्थसञ्चया इदमद्य मया लब्धं प्राप्स्ये मनोरथम् इदमस्तीदमपि मे भविष्यति पुनरेधनम् असो मया हतः शत्रुरे हनिष्ये चापरानपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी आढ्योऽभिजनवानस्मि पुण्योऽस्ति सदृशो मया यच्छे दास्यामि मोदिष्य इत्यज्ञानविमोहितः अनेकचित्तविभ्रान्ता मोहजालसमावृता
प्रसक्ता कामभोगेषु पतन्ति नरकेषु च आत्मसम्भावितस्तब्धा धनमानमदान्विता यन्ते नामयज्ञस्ते दम्भेना विधिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिता मामात्मपरदेहेषु प्रद्विषन्तोऽभ्यसूयकाः तानहं दिशतः क्रूरा संसारेषु नराधमा क्षिपाम्यजश्रमशुभा नासुरी शिवयोनिषु आसुरीं योनिमापन्ना मूढा जन्मनि जन्मनि मामाप्राप्यैव कौन्तेय ततो यान्त्यधमां गतिम् त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः कामः क्रोधस्तथा लोभस्तस्मादेतत्त्रयं त्यजेत् एतैर्विमुक्तः कौन्तेय तमोद्वारे स्त्रिभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परां गतिम् यः शास्त्रविधिमुत्सृज्य वर्तते कामकारत न स सिद्धिमवाप्नोति न सुखं न परां गतिम् तस्मात् छात्रं प्रमाणं ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्ता कर्म करितुमिहार्हसि। ओम तत्सदिति श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवासुर सम्पदविभागयोगो नाम षोडशोऽध्यायः। श्रीकृष्णार्पणमस्तु।